ओम श्री गणेशाय नमः। अथ श्री नारायण कवच। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षो विनिर्दिशेत्। आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतुकामदेवाधयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु
कक्षम यथावात सखो हुताशः गदे शनिस्पर्शनि विस्फुलिंगे निस्पिंढि निस्पिंढ जित प्रियासी कूष्मांडवैनायक यक्ष रक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमत प्रेतमात्री पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कंपयन् त्वं तिग्मधारा शिवरारि सैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं छन्द चन्द्र छादै द्विषामघोनां हर पाप चक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानि नः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसञ्जसायेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वांगं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीनारायणार्पणमस्तु राजोवाच यया गुप्तः सहस्राक्ष्यः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति
विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षो विनिर्दिशेत् आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाधयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्शनि विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमात्री पिशाचव्यप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारासि वरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं छन्दचन्द्रछादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः
यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यां तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः तातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसज्जसागेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साद्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्ष्यः सवाहान् नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्ये शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षो विनिर्दिशेत् आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः
पायान् नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासम् दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाधयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्तिने विष्णुररेन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदे शनिस्पर्शनि विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्यजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमात्री पिशाचव्यप्रग्रहघोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं छन्द चन्द्रछादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः तातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसञ्जसायेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः
योगधारणया स्वांगं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात्। श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामतिगतो विश्वरूपा शतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान्। श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्ष्यः सवाहा नृपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्ये शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षो विनिर्दिशेत्। आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतुकामदेवाधयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्याद्
गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदे शनिस्पर्शनि विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्य जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमात्री पिशाचव्यप्रग्रह घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चरमं छन्द चन्द्रछादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः तातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसञ्जसागेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीनारायणार्पणमस्तु राजोवाच यया गुप्तः सहस्राक्ष्यः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच
वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वरम सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि। सकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फडन्तं तत सर्वदिक्षो विनिर्दिशेत्। आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं। विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरार्चरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथ पारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः। रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारो वतु कामदेवाधयशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा। यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात्। कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः। मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः। नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररेन्द्रपाणिः। देवोपराह्ने मधुहोग्रधन्वां सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं। दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः। गदेश निस्पर्शनि विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्य जितप्रियासि। कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमतप्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वमतिग्मधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि
चक्षुंसि चरमं छन्द चन्द्रछादै द्विषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसञ्जसायेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्ष्यः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत सर्वदिक्षो विनिर्दिशेत्
आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चाप पाषाण्दधानोऽष्टगुणोऽष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाधयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्शनि विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्य जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमत प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारि सैन्य मीश प्रयुक्तो मम छिन्दि छिन्धि चक्षुंसि चरमं छन्द चन्द्रछादै द्विषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः
प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसञ्जसायेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान् श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्तः सहस्राक्ष्यः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं यथा ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वरमाह तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरुर्वो रुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्या दोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तो भ्रुवोर्मध्ये शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्दिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फडन्तं तत् सर्वदिक्षो विनिर्दिशेत् आत्मानं परमं ध्यायेद्धेयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरार्चरमासि गदेषु चाप पाषान्दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गे स्वटव्याजिमुखादिषु प्रभुः पायान्नृसिंहो सुरयोथपारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वसौमाध्वनियज्ञकल्पः स्वदष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथ विप्रवासे स लक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः
पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाद्धयशीर्षा मां पथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्या द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवताञ्चनान्ताद् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रपातो धर्मावनायोर्कृतावतारः मां केशवो गदया प्रातरव्याद् गोविन्द आसङ्गमवात्तवेणुः नारायणः प्राण उदात्तशक्तिर् मध्यन्दिने विष्णुररेन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेश उतार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्ध्यरिसैन्यमाशु कक्षं यथा वात सखो हुताशः गदेश निस्पर्शनि विस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढ्य जितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धान प्रमत प्रेतमात्री पिशाच विप्रग्रह घोरदृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चरमं छन्द चन्द्रछादै द्विषामघोनां हर पापचक्षुषां यन्नो भयं गृहेभ्यो भूतकेतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रेभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रियान्तु सक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत सत्येनानेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः तातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकं विजयसञ्जसायेन दंशितोऽसुरयोथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ समरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथस्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः स विमानो ह्यवाक्षिराः सवालखिल्यवचना दस्थेन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले
योधारयति चाद्रितः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतो विश्वरूपा शतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरान्। श्रीनारायणार्पणमस्तु।